ॐ गङ्गणपतये नमः श्रावणबुधवार्विशेष श्रीगणेशस्तुति नमस्ते गणनाथाय विघ्नेशाय नमो नमः विनायकाय देवेश सर्वेषां पतये नमः निर्गुणाय परेशाय परात्परतराय त्वयि अनादये च सर्वादिपूज्याय तु नमो नमः सर्वपूज्याय हे अम्ब दीनपालाय ते नमः ब्रह्मणे ब्रह्मणां चैव ब्रह्मदात्रे नमो नमः निराकाराय साकार रूपाय परमात्मने योगाय योगदात्रे ते शान्तिरूपाय वै नमः सदा ज्ञानघनायैव कर्ममार्गप्रवर्तिने आनन्दाय सदानन्दकन्दरूपाय ते नमः रजसा सृष्टिकर्ते ते सत्वतापालकाय च तामसेन प्रसंहस्रे गुणेशाय नमो नमः नानामायाधरायैव नानामायाविवर्जित मायिव्यमोहदात्रे वै माया मायिकते नमः स्वानन्दपतयेतुभ्यं सिद्धिबुद्धिवराय च सिद्धिबुद्धिप्रदात्रे च लम्बोदर नमोस्तु ते किं स्तौमि गणनाथ त्वं यत्र वेदाविसिस्मिरे शिवविष्णवादयश्चैव योगिनो योगरूपिणं जगाद गणनाथस्तु ततस्तं भक्तमुत्तमं वरं वृणु महाभाग कार्तवीर्यहृदीप्सितम्